च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वस्मन्याय च नमः उर्वृजाय च कल्याय च नमः वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुखेणाय च सुरथाय च नमः सूराय च ववेदिने च नमः बिल्मिने च कवचिने च नमः वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमः दुन्दुव्याय च अनन्याय च नमः दृष्णवे च प्रमिषाय च नमः विकाङ्गिणे च कुरिमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पत्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च सरस्याय च नमः नादेयाय च वैशन्ताय च नमः कोप्याय च भट्याय च नमः बीद्र्याय च तप्याय च नमः मेघ्याय च विद्युत्याय च नमः बर्ख्याय च बर्ख्याय च नमः बात्याय च रेक्म्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च